शिक्षकाः, उत्तरप्रदेश संस्कृत संस्थानस्य निदेशक महोदयाः, प्रशिक्षणप्रमुखाः, मम मित्रवत् येन सह अहं बहूनि वर्षाणि संस्कृतभारती संगठन कार्यं कृतवान्, रेलयाने प्रवासं कृतवान्। सुधिष्ठमहोदयाः, धीरज मैठाणी महोदयाः, सर्वेपि सम्बद्धाः अधिकारिणः मम मित्राणि, अपि च प्रशिक्षणे भागं स्वीकुर्वन्तः सर्वेपि प्रशिक्षणार्थिनः मित्राणि, भगिन्यः, भ्रातरश्च। अहं गतवर्षेपि अस्मिन् अवसरे उक्तवान्, अस्मिन् वर्षेपि आगतः अस्मि, अतः वार्षिक वक्ता इति वक्तुं शक्नुमः। शशिकान्त महोदयः मम मित्रमस्ति, सः मध्ये मध्ये आह्वयति। वयं सर्वे या कोरोना रूपी या समस्या आगता आसीत्, तस्याः समस्यायाः कृते वयं कृतज्ञतां ज्ञापयामः। यतोहि यद्यपि सा समस्या आसीत्, किन्तु यथा वदन्ति आपत्कालेपि अवसराणाम् अन्वेषणम्। यदि सा कोरोना समस्या न अभविष्यत् तर्हि एषा या ऑनलाइन व्यवस्था या अस्माकं समक्षे अस्ति, सा कदाचित् न अभविष्यत्। तदारभ्य कथं वयं समस्यायाः काले वयम् अवसरस्य अन्वेषणं कर्तुं शक्नुमः, तद् अस्ति आभासीय माध्यमेन प्रशिक्षणस्य व्यवस्था, वर्गाणां व्यवस्था, शिबिराणां व्यवस्था। उत्तर प्रदेश संस्कृत संस्थानम आवर्षम निरंतर रूपेण यथा गंगा प्रवहति तथैव प्रशिक्षण रूपी संस्कृत गंगां चालयति। प्रतिमासे भिन्न भिन्न प्रकल्पाः चलन्ति, भिन्नाः भिन्नाः कार्यक्रमाः भवन्ति। कक्षासु प्रशिक्षण वर्गेषु कुत्रचित् साप्ताहिक, मासिकं, वार्षिकं बौद्धिक सत्राणि अपि जायन्ते। यतोहि संस्थानस्य चिन्तनमस्ति यत् अत्र ये प्रशिक्षणे भागं स्वीकुर्वन्ति प्रशिक्षणार्थिनः, तेषां सर्वविध विकासः भवतु। न केवलं भाषात्मकं, न केवलं तेषां मुखे भाषा आगच्छेत्, अपि च बौद्धिकः विकासः अपि भवेत्। अतः बौद्धिकानि सत्राणि आयोज्यन्ते। अपि च काले काले कमपि एकम् अवसरं कल्पे, निमित्तं कल्पे एतेषां बौद्धिक सत्राणाम् आयोजनं भवति। यथा इदानीं गीता जयन्ती सन्निकटे अस्ति। वयं जानीमः प्रतिवर्षं मार्गशीर्ष मासस्य शुक्लपक्षस्य एकादशी तिथौ एषा मोक्षदा एकादशी वयं यां वदामः, तदा गीता जयन्ती आचरणम् आदेशे विश्वे अपि भवति। भिन्नाः भिन्नाः संस्थाः गीता जयन्ती दिवसे अपि च ततः प्राक् कालतः अपि एतस्याः आयोजनं कुर्वन्ति। गीता जयन्त्याः गीतोपदेशः मोक्षदा एकादशी दिवसे प्रदत्ता। यस्मिन् दिवसे गीतोपदेशः प्रदत्ता, सा एकादशी तिथि मोक्षदा एकादशी रूपेण आचर्यते। 5,000 वर्ष पूर्वं श्रीकृष्णः अर्जुनं निमित्तीकृत्य अस्माकं सर्वेषां जीवने याः समस्याः विद्यमानाः सन्ति, तासां सर्वासां समस्यानां सम्मुखीकरणं वयं कथं कुर्मः, अपि च कलियुगे जनाः कथं यदा तेषां जीवने समस्या आगमिष्यन्ति तदा ते कथम् एतेषां सम्मुखीकरणं कुर्युः इति निमित्तीकृत्य
श्रीकृष्णः द्वापरे अर्जुनं कुरुक्षेत्र युद्धक्षेत्रे धर्मक्षेत्रं कुरुक्षेत्रमस्ति तत्र सः बोधितवान्। तदा केवलम् अर्जुनस्य सम्मुखे समस्या आसीत्, अस्माकं सर्वेषां सम्मुखे अपि काले काले समस्याः आगच्छन्ति। अतः श्रीकृष्णः अर्जुनं वदति, यदा भवतः मार्गः उत्तमः भविष्यति, इत्युक्ते हिंदी भाषायां वदन्ति, यदि आपके फुट्स ठीक है तभी आपके रूट्स ठीक होंगे। इत्युक्ते यदि भवतः पदानि उत्तमानि सन्ति, भवतः मार्गः उत्तमः अस्ति, तदैव भवतः कार्याणि उत्तमानि भविष्यन्ति। अतः श्रीकृष्णः अर्जुनं बोधयति यत् भवान् युद्धं यदि न करोति तथापि सर्वं प्राप्तुं शक्नोति, यदि युद्धं न करिष्यति तथापि एतेषां मरणं तु भविष्यति एव, कौरवाणां नाशः तु भविष्यति एव। किन्तु श्रीकृष्णः वदति, वयं किमपि कर्मम् अकृत्वा न प्राप्नुमः। अतः सः वदति, कर्मण्येवाधिकारस्ते, भवतः अधिकारः कर्मण्येव अस्ति, भवान् कर्म करोतु। यदि वयं कर्म न कुर्मः, फलस्य इच्छां कुर्मः, तर्हि कर्म अपेक्षया फलं कथं वयं प्राप्नुमः। अतः फलं न, कर्म अपि आवश्यकमस्ति। कर्म विना कथं वयं फलं प्राप्तुं शक्नुमः। यदि वयम् अत्र कक्षासु नागच्छामः, अस्माकं मुखे कथं भाषा आगमिष्यति। अतः भाषा यदि आवश्यकी, तर्हि कर्म रूपी कक्षा स्वीकरणीया भविष्यति। अतः भगवद्गीतायां सप्तशत ये श्लोकाः सन्ति, तत्र सर्वाधिक चतुस्सप्तत्यधिक-500 श्लोकान् श्रीकृष्णः उक्तवान् अस्ति। अर्जुनः केवलं 84 श्लोकान् उक्तवान्। इत्युक्ते अर्जुनस्य एकस्य श्लोकस्य कृते श्रीकृष्णेन 6 श्लोकाः उक्ताः। यदा तदैव अर्जुनस्य मनसि याः विद्यमानाः समस्याः आसन्, तासां समस्यानां सम्मुखीकरणम् अभवत्। यः अर्जुनः आरम्भे न योत्सीति गोविन्दम् इति वदति स्म, सः अर्जुनः अन्ते करिष्ये वचनं तव, यद् भवान् वदिष्यति तद् अहं करिष्यामि। तम् अर्जुनं श्रीकृष्णः स्वकीय वाण्या प्रबोधितवान्। तदा समस्या केवलम् अर्जुनस्य सम्मुखे आसीत्। अस्माकं सर्वेषां जीवने अपि काले काले समस्याः आगच्छन्ति, किन्तु प्रश्नः भवति, अस्माकं मार्गदर्शकः कः अस्ति, अस्माकं परामर्शकः कः अस्ति, वयं कस्मात् परामर्शं स्वीकुर्मः, वयं कस्मात् ज्ञानं प्राप्नुमः, वयं कस्मात् मार्गदर्शनं प्राप्नुमः। अस्माकं मार्गदर्शकः शकुनी अस्ति, मंथरा अस्ति, अथवा श्रीकृष्णः अस्ति। अस्माकं जीवनस्य बहु किमपि अस्माकं यः मार्गदर्शकः अस्ति, अस्माकं यः परामर्शकः अस्ति, तस्य उपरि आश्रितः भवति। अतः गीता वदति, भवतः जीवने मार्गदर्शकः कः अस्ति, भवतः परामर्शकः कः अस्ति, भवान् कस्मात् परामर्शं स्वीकरोति। अतः केवलम् एतद् न, अतः वदति, यद्यदा चरति श्रेष्ठः तत्तदेवेतरो जनः। यथा वयम् आचरणं कुर्मः, यथा अहम् आचरणं करोमि, तथैव अन्ये जनाः आचरणं करिष्यन्ति। अहं वचनं वदामि, तस्य जनाः पालनं न करिष्यन्ति। अहं यत् आचरणं करोमि, तस्य जनाः पालनं करिष्यन्ति। इदानीं वयं एकस्याः भगिन्याः, संभवतः संजीवनी भगिनी अस्ति, तस्याः गृहस्य 2 बालौ अत्र पुरुषोत्तम योगस्य संपूर्णं पारायणं कृतवन्तः। लघु अध्यायः अस्ति, 20 श्लोकाः। भगवद्गीतायाम् अध्याय 2 अस्ति, यत्र 20 श्लोकाः सन्ति।
सर्वतो बृहत् अध्यायः अन्तिमाध्यायः अस्ति यत्र 8 श्लोकाः सन्ति। तस् तयोः बालयोः श्लोकपाठनं श्रुत्वा अत्र अहं कमेंट मध्ये पश्यन् आसम्, बहवः बहु उत्तमं बहु शोभनं वाह वाह इत्यादि करताडनं कुर्वन्तः आसन्। बहवः प्रसन्नाः। बहूनाम् अस्मिन् काले इच्छा जागता सद् मम पुत्रः मम भ्राता मम भगिनी मम पौत्रः अपि एतादृशः भवतु। किन्तु सा संजीवनी भगिनी केवलं वचनेन न बोधितवती। अतः वदति यद्यदाचरति श्रेष्ठः, कृति द्वारा सा भाषणं न कृतवती, सा कृति द्वारा दर्शितवती यत् बालयोः आचारं व्यवहारं दृष्ट्वा अत्र वयं सर्वे अहमपि प्रसन्ना यद् वाह एतादृशः बालः। कदाचित् एतयोः बालयोः विद्यालये संस्कृतं न स्यात्, विद्यालये कदाचित् इंग्लिश मीडियम स्यात्, सीबीएसई विद्यालयः स्यात्, किन्तु सा अहं चिन्तयामि सा निश्चयेन गृहे तस्याः आचारस्य व्यवहारस्य गृहस्य प्रवेशे कारणतः एतौ बालौ इदानीं भगवद्गीतां स्मरन्तः सन्ति। अहं दृष्टवान् एते नेत्रे निमील्य पठन्तौ आस्ताम् अदृष्ट्वा। अतः भगवद्गीता वदति यद्यदाचरति श्रेष्ठः, अस्माभिः आचरणेन समाजः शिक्षणीयः अस्ति। संस्थानस्यपि एतदेव उद्देश्यमस्ति, एतेषां प्रशिक्षकाणामपि एतदेव उद्देश्यमस्ति, अधिकारिणामपि एतदेव उद्देश्यमस्ति। भगवद्गीता अपि एतदेव वदति, श्रीकृष्णः अपि एतदेव 5,000 वर्ष पूर्वम् उक्तवान्। अद्यत्वे अनेके मोटिवेशनल गुरवः सन्ति, यान् वयं प्रेरकाः इति वदामः। यदा अस्माकं जीवने समस्या भवति यथा वयम् अथवा यदा वयं किञ्चित् खिन्ना भवामः, किञ्चित् मोटिवेट करोतु। किन्तु 5,000 वर्ष पूर्वम् एतद् गीतारूपी मोटिवेशनल स्पीच भाषणं श्रीकृष्णेन कुरुक्षेत्रे कृतमासीत्। अतः केवलं गीता, एकः महोदयः गीतायाः वेदनाम् आरम्भे उक्तवान्, निश्चयेन तस्य कथनम् उत्तमम् अस्ति। केवलं वयं गीता विषये भाषणं न कुर्मः, गीतायाः पूजां न कुर्मः, गीता विषये प्रशंसा वाक्यानि न वदामः, गीतायाः महत्त्वं न वदामः, अपि च गीतायां यत् निहितमस्ति, गीतायां यत् उक्तमस्ति तद् वयं स्वकीय जीवने धारयामः। अतएव भारतस्य यानि प्रतिष्ठित प्रबंधन संस्थानानि सन्ति, IIT भवतु IIM भवतु, तत्र प्रबंधन शास्त्र रूपेण भगवद्गीता पाठ्यते। अनेके अनेके जनाः ये व्यापार क्षेत्रे सन्ति, वाणिज्य क्षेत्रे सन्ति, ते संस्कृत छात्राः न सन्ति, तेषां विषयः भिन्नः, किन्तु भगवद्गीतां स्वीकृत्य कथं व्यापारः कर्तुं शक्यते, कथं व्यापार क्षेत्रे यदि समस्या आगच्छन्ति तासां समस्यानां निवारणं कर्तुं शक्यते, एतत् सर्वं बोधयन्ति भगवद्गीतां स्वीकृत्य। अतः भगवद्गीतां याम् अस्माकं जीवने प्रतिपदं प्रतिक्षणं याः समस्या आगच्छन्ति तासां निवारणम् अस्ति। अतएव संविधानस्य भारतीय संविधानस्य मूलप्रति अस्ति, तत्र गीतोपदेशं कुर्वन् श्रीकृष्णस्य चित्रम् अस्ति। तदपि चित्रं तत्र, यद्यपि तत्र अनेकानि चित्राणि सन्ति, किन्तु गीतोपदेशस्य चित्रं कुत्र अस्ति? यत्र नीति निर्देशक तत्त्वानि यस्मिन् भागे सन्ति, तत्र भगवद्गीतायाः गीतोपदेशं कुर्वन् श्रीकृष्णस्य चित्रमस्ति। गीता रहस्यं पठित्वा तिलकः पूर्ण स्वराज्यस्य याचनां कृतवान्। गांधीजी हिंद स्वराज्यस्य आरम्भं से प्रेरणां भगवद्गीता द्वारा प्राप्तवान्। अतएव सः उत्तराखण्डे कौसानी मध्ये अनासक्ति योग इति गीतां लिखितवान्। केवलं वर्तमाने एव न, अपितु ये देशस्य स्वतन्त्रतां
स्वतन्त्रतायाः निमित्तं यैः युद्धं कृतं, ये आन्दोलनं कृतवन्तः, ये स्वकीय आत्मबलिदानं कृतवन्तः, एतेषां सर्वेषां प्रेरणाकेन्द्रम् आसीत् श्रीमद्भगवद्गीता। गीता अस्माकं जीवनं कथं भवतु, अस्माकम् आचारः कथं भवतु, अस्माकं व्यवहारः कथं भवतु, एतत् सर्वं वदति। वदति तुल्यनिन्दा स्तुतिर्मौनी, निन्दा भवतु, स्तुतिः भवतु, या कापि समस्या भवतु, वदन्ति सन्तुष्टो येन केनचित्, सर्वस्यामपि परिस्थितौ सन्तुष्टः भवतु, सुखं भवतु अथवा दुःखं भवतु, लाभः भवतु अथवा हानि भवतु, मानं करोति कश्चन अथवा अपमानं करोति, तिरस्कारं करोति अथवा कश्चन पुरस्कारं ददाति, या कापि परिस्थितिः भवतु, अस्माभिः समभावेन स्थातव्यं, भाव्यम्। एतादृशम् आचरणं कर्तुं गीता बोधयति। कीदृशः जनः भवतु, कीदृशः अस्माकम् आचारः भवतु, एतत् सर्वं श्रीकृष्णः स्वकीय आचरणेन बोधयति। अतः कालः अधिकः नास्ति, अहम् अधिकं वदाम्यपि न। मम विश्वासः अस्ति भाषणस्य अपेक्षया आचरणं भवतु, तस्य अधिकं प्राधान्यं भवतु। अतः अत्र ये शिक्षकाः मम मित्राणि पाठयन्ति, तेभ्यः सर्वेभ्यः मम पक्षतः अभिनन्दनानि सन्ति, धन्यवादः अस्ति। ते सर्वे अपि बहु परिश्रमेण पाठयन्ति। तद् एतेषाम् अत्र ये विद्यमानाः छात्राः सन्ति, एतेषां मुखात् यानि वचनानि निर्गच्छन्ति, तानि वचनानि एव एतेषां परिश्रमं द्योतयन्ति। एतेषां परिश्रमः कीदृशः अस्ति, अत्र विद्यमानानां छात्राणां व्यवहारेण भाषया ज्ञायते। तत् कथनस्य आवश्यकता नास्ति, केवलम् एतेव न, अनेके अपि सहस्रशः जनाः पठन्ति, शताधिक शिक्षकाः पाठयन्ति। तेषां सर्वेषां परिश्रमः श्लाघ्यः अस्ति। अधिकारिणां चिन्तनं, प्रेरणं, विचारः सर्वं श्लाघ्यः अस्ति। अतः एतस्मिन् अवसरे अहम् एतावदेव उक्त्वा विरमामि। जयतु संस्कृतं, जयतु भारतम्। सर्वेभ्यः नमो नमः। सर्वप्रथमम् अस्यां सभायाम् आभासिकरूपेण समुपस्थिताः अस्माकं ज्येष्ठाः, तान् सर्वान् ज्येष्ठान् अहं धन्यवादज्ञापनं करोमि। प्रशिक्षकान्, सभायां कारणभूताः प्रशिक्षुजनान् च प्रणम्य धन्यवाद आभारज्ञापनं च करोमि। मदीयम् अत्यन्तं सौभाग्यं यत् आभारं वक्तुम् अस्य सत्रस्य संचालक महोदयेन अहम् आदिष्टो अस्मि। अस्याः सभायाः गौरववर्धकेभ्यः अस्माकं मार्गदर्शनं कृतवद्भ्यः आदरणीयेभ्यः अतिथिमहोदयेभ्यः अहं सर्वप्रथमं धन्यवादान् आभारं च वितनोमि, ये स्वीयं बहुमूल्यं समयम् अस्मभ्यं दत्तवन्तः। अहम् एकवारमेव दूरवाणीं कृतवान्, तदा झटिति वार्ता जाता, महोदयेन उक्तम् अस्तु आगच्छामि, चिन्ता नास्ति। अतः कोटिशः धन्यवादः महोदय। भूरिशः तन्निमित्तं धन्यवादः। अस्मिन्
एवक्रमे अस्माकं सौभाग्येन सभायाम् उपस्थिताः सन्ति अस्माकम् अभिभावकाः, येषां सान्निध्ये उत्तरप्रदेश संस्कृत संस्थानं संस्कृत भाषा शिक्षण कक्षा योजना गतिशीला अस्ति, निरन्तरं गतिशीला वर्तते। एवं भूताः वयं सर्वे महोदयानां सान्निध्यं सम्प्राप्य गद्गदाः सम्पूरिताः च। अतः अध्यक्षवर्येभ्यः धन्यवादान् कार्तज्ञं च प्रकटयामि। तथा च अस्मभ्यं सर्वदैव सततं निरन्तरं येषां संयोजनं च मार्गदर्शनं च लभ्यते, तादृशाः योग्याः कुशलाः समन्वयकाः श्रीमतः धीरज मेठानी महोदयाः अत्र उपस्थिताः सन्ति। महोदयेभ्यो अपि अहं धन्यवादान् आभारं च वितनोमि। पुनश्च अस्माकं परिश्रमिणः प्रशिक्षेभ्यः मित्रेभ्यः अस्माकं दीनदयाल महोदयः, नूतन विष्णु रेग्मी महोदयः, अजय कुमार महोदयः च सर्वेभ्यो महोदयेभ्यो निज आभारं प्रकटयामि। पुनश्च यान विना एषा सभा एव नास्ति इत्युक्ते अस्माकं श्रोतृगणः संस्कृत ज्ञान पिपासवः प्रशिक्षु बान्धवाः समुपस्थिताः सन्ति, तेभ्यः सर्वेभ्यः अपि अहं धन्यवादान् ददामि। वदतु संस्कृतं, जयतु भारतम्। गुरु महोदय, अहम् एक श्लोक गीता वक्तुम् इच्छामि। अरे किलो घी खरीद ले, खुशबू घी खरीद ले। शुरू कर दे। यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धर तत्र श्रीर्विजयो भूतिर्ध्रुवं नीतिर्मतिर्मम। अर्थात गीतास्य प्रतीकात्मक स्वभाव अस्ति। प्रतीकात्मक स्वभाव अस्ति। श्लोकस्य अर्थं यत्र कृष्णार्जुन अस्ति तत्र सफलता अवश्यमेव भविष्यति। श्रीकृष्णः अस्माकं मनः अस्ति। सजगबुद्ध्या मनः अस्ति। अर्जुन एव अस्माकम् इच्छा अस्ति। अस्माकं शरीरं रथः अस्ति। तदा कुरुक्षेत्रम् अस्माकं निवासस्थानम् अस्ति। कुरुक्षेत्रम् अस्माकं पुरतः, पृष्ठतः, वामतः, दक्षिणतः च सर्वत्र अस्ति। यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धर तत्र श्रीर्विजयो भूतिर्ध्रुवं नीतिर्मतिर्मम। धन्यवादः महोदय। धन्यवादः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखमाप्नुयात्। ॐ शान्ति शान्ति शान्ति। श्री गुरुभ्यो नमः।
भारत माता की जय। शुभरात्रि। धन्यवाद। शुभरात्रि।